शंससि यश्रेय एतयोरेकम् तन्मे ब्रूहि सुनिश्चितम्। श्री भगवानुवाच संन्यास कर्म योगस्य निश्रेय सकराबुभो तयोस्तु कर्म संन्यासात् कर्मयोगो विशिष्यते। गेयस नित्य संन्यासी यो न दृष्टि न कांक्षति निर्द्वंद्वो हि महाभागो सुखं बन्धात् प्रमुच्यते। सांख्य योगो पृथक् बालाः प्रवदन्ति न पंडिताः। एकमप्यास्ति तत् सम्यक् उभयोर्विन्दते फलम्। यत्सांख्ये प्राप्यते स्थानम् तद्योगैरपि गम्यते। एकं सांख्यं च योगं च यपश्यति स पश्यति। संन्यासस्तु महाबाहो दुःखमाप्तुमयोगतः। योगयुक्तो मुनिर्ब्रह्मा नचिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः। सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति। युक्तो मन्येत तत्त्वभित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् सपन् स्वसन् प्रलपन् विसृजन् गृह्णन् उन्निशन् निमिशन्नपि। इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याधाय कर्माणि संगं त्यक्त्वा करोति यः। लिप्यतेन स पापेन पद्मपत्रमिमाम्बसा। कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति संगं त्यक्त्वात्मशुद्धये। युक्तकर्म फलं त्यक्त्वा शान्तिमाप्नोति नैश्चितिम्। अयुक्तः कामकारेण फले सक्तो निबद्धते। सर्वकर्माणि मनसा संन्यस्यास्ते सुखं वसि। नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः। न कर्माफलसंयोगं स्वभावस्तु प्रवर्तते। नादत्ते कस्यचित् पापं न चैवाशु कृतं विभुः। अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः। ज्ञानेन तु तदज्ञानं येषां नासीतमात्मनः येषामादित्यवज्ञानं प्रकाशयति तत्परम्। तद्बुद्धयस्तदात्मानः तन्निष्ठास्तत्परायणः गच्छन्त पुनरावृत्तिम्
ज्ञान निर्धूत कल्मषः विद्या विनय संपन्ने ब्राह्मणे गभिहस्तिनि सुनि चैव श्वपाके च पंडिता समदर्शिनः इहैव तेर्जितः सर्वः येषां सामने स्थितं मनः निर्दोषं हि समं ब्रह्मा तस्माद् ब्रह्मणि ते स्थितः अप्रहृष्ये प्रियं प्राप्य लोभिजे प्राप्य चाप्रियम् स्थिरबुद्धिरसं मूढः ब्रह्मविद्ब्रह्मणि स्थितः ॐ दशदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोग नाम पञ्चमोऽध्यायः हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ कार्यक्रम शेषरे डॉक्टर शंकर।